बालमोदिनी कथा स्वानुकूलतया अर्थकथनम्। कदाचित् उभौ सुहृदौ तीर्थयात्रां कुर्वन्तौ आस्ताम्। बहूनि दिनानि यावत् मार्गभ्रष्टौ भूत्वा वने क्षुद्बाधया पीडितौ सन्तौ तौ इतस्ततः अटितवन्तौ। एवम् अटन्तौ तौ कञ्चित् ग्रामं प्रविष्टवन्तौ। मार्गे गच्छन्तौ तौ कस्यचित् गृहस्य पुरतः जनसम्मर्दं दृष्टवन्तौ। तत्र देवपूजा प्रचलति स्म। तस्मिन् दिने समापनदिनम् आसीत् इति कारणतः ग्रामस्य प्रमुखेण भोजनव्यवस्था परिकल्पिता आसीत्। निकटवर्तिभ्यः ग्रामेभ्यः बहवः जनाः तत्र आगताः आसन्। एतौ अपि भोजनार्थं तत्र गतवन्तौ। ग्राममुख्येन समाहृतौ तौ पङ्क्तौ भोजनार्थम् उपविष्टवन्तौ। तयोः पुरतः अपि पूर्णस्थालिका स्थापिता, भोजनं परिवेशितम् एव। भोजनात् पूर्वं जनाः युक्ताहारविहारस्य योगो भवति दुःखः इत्यादीन् गीतायाः श्लोकान् वदन्तः आसन्। द्वयोर्मध्ये एकः तत् श्रुत्वा बहोः कालात् अनन्तरम् एतादृशम् उत्तमं भोजनं लब्धमिति सत्यम्, किन्तु विरलतया लब्धम् इति कारणतः अधिकं खादेयं चेत् मम तीर्थयात्रायां विघ्नः भवेत्, ततः मम यात्रासङ्कल्पः खण्डितः भवेत् इति चिन्तयन् मितप्रमाणेन आहारं स्वीकुर्वन् सुहृदमपि तदेव अस्मारयत्। स्वल्पकालानन्तरं जनाः अहं वैश्वानरो भूत्वा पचाम्यन्नं चतुर्विधम् इति श्लोकम् अवदन्। तं श्रुत्वा द्वितीयः हृष्टः जातः। अन्तः स्थितः वैश्वानररूपः भगवान् एव भुक्तम् अन्नं पाचयति। बहोः कालात् अनन्तरं भोजनं लब्धमस्ति। इतः परं कदा प्राप्नुयाम् इति न जाने। अतः अद्य भूरिभोजनम् एव करणीयं मया इति विचिन्त्य तेन भूरिभोजनं कृतम्। अधिकं भुक्तम् इति कारणेन अचिरात् सः उदरपीडया व्याकुलः सन् भूमौ लुठन् अवदत्, भगवान् गीतायां मिथ्या वदति, पचाम्यन्नं चतुर्विधम् इति वचनेन जनान् भ्रामयति च, सः असत्यकथकः। एतस्य अवस्थां दृष्ट्वा सहपथिक अवदत्, भोः, ईश्वरस्य वचनं न अन्यथा। तत्पूर्वं वासुदेवः युक्ताहारविहारता स्यात् इति वाक्यमपि अकथयत्। भवता तु तत्र अवधानं न दत्तम्। अयुक्ताहारः दुःखदः भवति, भगवता सत्यमेव उक्तम् इति। सत्यमेव ननु लोके जनाः स्वानुभवानुरूपान् एव शास्त्रोपदेशान् गृह्णन्ति इति।